இரண்டாவது தசகம் பகவத் சௌந்தர்யம். சாந்திரானந்தா ராகம். சூரியஸ்பர்த்தி கிரீடமூர்ಧ್ವತಿಲಕ ಬ್ರೋದ್ಭಾಸಿ ಬಾಲಾಂತರಂ ಕಾರುಣ್ಯಾಕುಲನೇತ್ರಮಾತ್ರ ಹಸಿತೋಲ್ಲಾಸಂ ಸುನಾಸಾಪುಟಂ ಕಂಠೋದ್ಯನ್ಮಕರಾಪಕುಂಡಲಯುಗಂ ಕಂಠೋಜ್ವಲನ್ ಕೌಸ್ತುಭಂ त्वत्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे। केयूराङ्कतकङ्कणोत्तममहारत्नाङ्गुलीयाङ्गित श्रीमद्बाहुचतुष्कशङ्कतगदा शङ्कारिपङ्केरुहां काञ्चित् काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपतां मूर्तिं तवार्चिच्चितं। यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिदानतोऽपि मधुरं माधुर्यदुर्यातपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वत्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो। तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका शिरधरं नास्ते स्वभक्तेष्वपि तेनास्याः पतकष्टमच्युतविभो त्वत्रूपमानोग्यक प्रेमस्थैर्यमया दशा बलबला चापल्यवार्तोऽतभूत् लक्ष्मीस्तावकरामणीयकहृदैवेयं परश्वस्तिरेति अस्मिन्नन्यपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। एतद्ध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयिता प्रस्तावतत्तातराम् एवं भूतमनोज्ञता नवसुता निष्यन्दसन्दोहनं त्वत्रूपं परचित्रसायनमयं चेतोहरं शृण्वतां। सत्यः प्रेरयते मदिं मदयते रोमाञ्जयत्यङ्गहं व्यासित्सित् सत्यभिसीतपाष्पविसरैः आनन्दमूर्च्छोद्भवैः। एवं भूतदया हि भक्त्यभिहितो योगस्वयोगद्वयात् कर्मज्ञानमयात् वृषोत्तमधरो योगीश्वरैर्गीयते। सौन्दर्यैकरसात्मके त्वयि खलु प्रेमप्रकर्षात्मिका भक्तिर्निःश्रममेव विश्वपुरुषैः लभ्या रमा वल्लभ। निष्कामं नियतस्वधर्मचरणं यत्कर्म योगापितं तत्तूरेत्य बलं यतोपनिषत् ज्ञानोपलभ्यं पुनः। तत्तद्व्यक्तदया सुतर्कमधरं चित्तस्य तस्मान् विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी। अध्यायासकराणि कर्मपटलानि आश्चर्यनिर्मला बोधे भक्तिपते तवाभ्युचितामायान्ति किं तावत्। क्लिष्ट्वा तर्कपते परं तव वपुः ब्रह्माख्यमन्ये पुनः चित्राद्वं रुचेर्विचिद्यभिः बहुभिः सिद्ध्यन्ति जन्मान्तरैः। त्वद्भक्तिस्तु कदा रसामृतझरी निर्मञ्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतस्तन्वती। सत्यः सिद्धिकरी जयत्य विभो वैवास्तु मे त्वत्पद प्रेमप्रौढिरसात्मधृता धृततरं पातालयाधीश्वर। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।